ओम नमो वासुदेवाय स्वाहा। इदं वासुदेवाय। यस्मक्षरमतीतोः मक्षरादपि चोत्तम अतोऽस्मि लोके वेदे प्रथित पुरुषोत्तमः। ओम नमो वासुदेवाय स्वाहा। इदं वासुदेवाय। यो मामेव न सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत। ओम नमो वासुदेवाय स्वाहा। इदं वासुदेवाय। इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृत्य कृत्यश्च भारत। ओम नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। ओम तत्सदि श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योग नाम पंचदशोऽध्यायः। हरि ओम तत्सत्। ओम नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। भवानी सहितं नमामि कर्पूरेण मनोहरेण सुवर्णपात्र दर्शन्तेन सदीपभासा सदागतेन नीराजनाय पुरसंस्तपूर्वे। ॐ अग्निदेवता। ଜଳେନ ଶୀତଳୀକରଣଂ। ଦେ, ଫୁଲ ଟିକେ ଧର, ଦେ, ଫୁଲ ଟିକେ ଧର। ଫୁଲ ପଇସା ରଖିଥିବ କି ସବୁଥିରେ ଦେଇଦେଇଥିବ। ତାକୁ ତ ଯେତେ ତମେ ଫୁଲ ଦିଅ, ତାକୁ ସେ ସବୁ ସାରିଦେବ। ପୂଜା ସବୁ ସବୁଥିରେ ସରିଯିବ। ଓମ୍ ଦେହନାଥं महिमां ଚତୁର୍ଥं ତତ୍ର ପୂର୍ବେ ସଭ୍ୟାସन्ति ଦେବାः। ଓମ୍ ରାଜାଧିରାଜାୟ ପ୍ରସୟସାୟ ନମో ବୈ ବୈଶ୍ରବଣାୟ କୁର୍ମେ ସме କାମନ କାମ କାମାୟ ମହ୍ୟं କାମେଶ୍ୱର ବୈଶ୍ରବଣो ଦଦାତୁ କୁବେରାୟ ମହାରାଜାୟ ନମୋ ନମଃ। ଓମ୍ ବିଶ୍ୱତତ୍ତ୍ୱଭୂତ ବିଶ୍ୱତୋ ବିଶ୍ୱତସ୍ମାସଂଭୂଭ୍ୟାं ଝମପି ଚ ପତନି ଦ୍ୟାवा ଭୂମି ଜନୟନ୍ତ ଦେବ ଏକଃ। ଯଜ୍ଞେଶ୍ୱର ନାରାୟଣାୟ ସୟୁଧାୟ ଶଙ୍କୁପଙ୍ଗାୟ ସପରିବାରାୟ ପୁଷ୍ପାଞ୍ଜଳି। ମୁଣ୍ଡିଆ ଟିକେ ପାରୁ ସେଠି।